अस्मद्गुरुभ्यो नमः अस्मत्परमगुरुभ्यो नमः अस्मत्सर्वगुरुभ्यो नमः श्रीमते रामानुजाय नमः अस्मद्गुरुपरम्परायै नमो नमः। यो श्रीशैलेशतया पात्रं धीभक्त्यादिगुणार्णवं यतीन्द्रप्रवणं वन्दे रम्यजामातरं मुनिम्। यो नित्यमच्युतपदाम्बुजयुग्मरुक्मव्यामोहदस्तडितराणि तृणाय मेने अस्मद्गुरोर्भगवतोऽस्य दयैकसिन्धोः रामानुजस्य चरणौ शरणं प्रपद्ये। श्रीमद्वेदान्तदीपे तृतीयाध्याये तृतीये पादे चतुर्विंशम् अधिकरणं शब्दादिभेदाधिकरणम्। नानाशब्दादिभेदात् इति एकसूत्रात्मकम् इदम् अधिकरणम्। तत्र ब्रह्मविद्यानां ब्रह्मप्राप्तिरूपम् एकमेव फलं यद्यपि सर्वासां ब्रह्मविद्यानां ब्रह्मप्राप्तिरूपम् एकमेव फलं तत्तु निश्चितं, तथापि तत्र भेदः। फलदृष्ट्या तु सर्वाः अपि विद्याः एकस्वरूपाः एव, यतोहि फलं तु एकमेव, मोक्षः ब्रह्मप्राप्तिः। तथापि तासु ब्रह्मविद्यासु स्वरूपभेदः वर्तते। स्वरूपभेदः कथम् इति चेत् शब्दादिभेदात् स्वरूपभेदः। तत्र श्रुतिः वेदः तस्य भेदात् शब्दभेदात् तासु विद्यासु तेषु ब्रह्मोपासनेषु सर्वेष्वपि भेदः निर्धार्यते। अतः स्पष्टयन्ति एतानि उपासनानि विभिन्नानि, एताः ब्रह्मविद्याः भिन्नभिन्नाः, नाना न एकस्वरूपाः, सर्वेपि भिन्नभिन्नाः। कुतः? शब्दादिभेदात्। तदादौ अस्य अधिकरणस्य पारायणम्। सद्विद्या दहरविद्या शाण्डिल्यविद्या भूमविद्यादिकाः ब्रह्मोपासनरूपाः ब्रह्मप्राप्तिफलाः किमेकविद्या उत नाना इति संशयः। उपास्यस्य ब्रह्मणः फलस्य च एकत्वात् वेद उपासीता इति च पर्यायत्वात् एकविद्या इति पूर्वः पक्षः। ब्रह्मणः एकत्वेपि जगदेककारणत्व अपहतपाप्मत्वाद्यनुबन्धभेदहेतुभिः पूर्वकाण्डोदित अनुबन्धभेदहेतुभिः शब्दान्तरादिभिरेव अनुबन्धभेदमापन्नाः नानाभूताः विद्याः इति राद्धान्तः। शब्दान्तरादिभिः तत्र तत्र उदितैरेव विद्याभेदसिद्धावपि इह पुनर्वचनम्। ब्रह्मप्राप्तिहेतुभूतं वेदान्तोदितं ज्ञानम् अविधेयम् इति कुदृष्टिनिरासार्थम्। सूत्रार्थस्तु सद्विद्या भूमविद्यादिकाः नानाभूताः ब्रह्मणः एकत्वेऽपि सत् भूमा अपहतपाप्मत्वादिशब्दभेदात्। आदिशब्दात् अभ्यास संख्या गुण प्रक्रिया नामधेयानि गृह्यन्ते इति शब्दादिभेदाधिकरणम्। ब्रह्मविद्याः 32 संख्याकाः तत्र प्रधानरूपेण विद्यमानाः वारं वारम् अनुसन्धीयमानाः सद्विद्या दहरविद्या भूमविद्या शाण्डिल्यविद्या इत्यादिकाः सर्वाः अपि भिन्नभिन्नशब्दैः उच्यमानाः ब्रह्मविद्याः एव।
तत्र सर्वत्रापि उपासनमपि ब्रह्मतत्त्वस्यैव। अतः ब्रह्मोपासनरूपाः इमाः ब्रह्मविद्याः। फलमपि सर्वासां ब्रह्मविद्यानाम् एकमेव, ब्रह्मप्राप्तिः फलम्। अतः ब्रह्मप्राप्तिफलाः अपि इमाः ब्रह्मोपासनरूपाः ब्रह्मप्राप्तिफलाः शाण्डिल्यविद्या भूमविद्या इत्यादिभिः उच्यमानाः ब्रह्मविद्याः। एताः ब्रह्मविद्याः एकविद्याः उत नाना इति संशयः। भिन्नभिन्नाः एव इमाः विद्याः अथवा एकस्वरूपाः एव इति संशयः। एकस्वरूपाः एव इति पूर्वः पक्षः। नानारूपाः इमाः विद्याः इति सिद्धान्तः। एकस्वरूपाः एव इति वदतां पूर्वपक्षिणाम् अयमाशयः। सर्वाः अपि ब्रह्मविद्याः एव, सर्वत्रापि उपासनमपि ब्रह्मतत्त्वस्यैव। अतः ब्रह्मोपासनरूपाः एव इमाः विद्याः। फलमपि सर्वासां ब्रह्मविद्यानाम् एकमेव ब्रह्मप्राप्तिः। अतः सर्वाः अपि इमाः विद्याः समानरूपाः एव, भिन्नाः न, एकस्वरूपाः एव इति प्रबले पूर्वपक्षे प्राप्ते उच्यते सिद्धान्तिभिः। नाना इमाः ब्रह्मविद्याः नाना भिन्नभिन्नस्वरूपाः। कुतः? शब्दान्तरादिभेदात् अथवा शब्दादिभेदात्। सर्वत्रापि शब्दस्तु भिन्न एव। सर्वाः अपि ब्रह्मविद्याः एव, परन्तु एकत्र शाण्डिल्यविद्या इति शब्दः, अपरत्र भूमविद्या इति शब्दः, अन्यत्र सद्विद्या इति शब्दः, अपरत्र तु दहरविद्या इत्येवं रूपेण शब्दः। शब्दः तस्य तस्य वाचकरूपेण उच्यमानः भिन्नः एव भवति। अतः शब्दभेदात् विद्याभेदः। परन्तु तत्र उपासनम् एकस्यैव खलु, ब्रह्मप्राप्तिरूपफलमपि एकमेव खलु। फलमपि एकमेव, उपासनमपि एकमेव ब्रह्मतत्त्वस्यैव। तथापि शब्दभेदात् विद्याभेदः। अन्यथा 32 संख्यागणनादि पुरस्सरम् उपपादनम् अनपेक्षितं स्यात्। भिन्नत्वादेव खलु उच्यते। अतः स्पष्टयन्ति तत्र शब्दः भिन्नः, केवलं शब्द एव भिन्नः इति न, तत्र उच्यमानाः गुणाः अपि भिन्नाः भवन्ति। एकत्र अपहतपापत्वादिकम् उच्यते, अपरत्र जगत्कारणत्वम् उच्यते, अपरत्र जगदेककारणत्वम् उच्यते। एवञ्च भिन्नभिन्नरूपेण गुणानामपि कीर्तनं भवति। अतः स्पष्टयन्ति तत्र ब्रह्मविद्यासु ब्रह्म अनुबन्धित्वेन उच्यमानाः स्वरूपाः गुणाः अपहतपाप्मत्वादयः भिन्नाः भवन्ति। अतः भेदः। एवं पूर्वकाण्डोदित अनुबन्धभेदहेतुभिः अपि पूर्वकाण्डे इति चेत् मीमांसायां पूर्ववेदभागे यदुच्यते तदनुसृत्यैव अत्रापि उपपादनं भवति। तत्र कर्माराध्यत्वेन उक्तं परब्रह्म अत्र ज्ञानाराध्यत्वेन रूपेण उच्यमानं भवति। अतः एकस्यां विद्यायां यत् स्वरूपम् उच्यते तदपेक्षया अत्र उच्यमानं स्वरूपम् इत्याकारकं भिन्नमेव भवति। तदीय गुणभेदात्, आकारभेदात्, स्थलभेदात्, शब्दभेदात् अपि इमाः विद्याः
भिन्नाः एव भवन्ति। एकफलाः एकोपासनाः इति कृत्वा एकस्वरूपाः एव इमाः सर्वाः अपि ब्रह्मविद्याः इति वक्तुं न शक्यत एव इति तात्पर्यम्। पूर्वकाण्डोदित अनुबन्धहेतुभिः शब्दान्तरादिभिः एव अनुबन्धभेदमापन्नाः नानाबुद्धभूताः विद्याः। अन्यान्यशब्दैः अपि उच्यते, अन्यान्यशब्दैः तत्तद्विद्यायाम् उपपाद्यमानगुणानाम् उपपादनमपि क्रियते। अतः विद्याभेदः सिद्धो भवति। नानाभूताः इमाः विद्याः अनुबन्धभेदमापन्नाः तां विद्याम् अनुसृत्य उच्यमान विशेषाः भिन्नाः भवन्ति। शाण्डिल्यविद्यायाम् एकः अनुबन्धः उच्यते, दहरविद्यायाम् अन्यः अनुबन्धः उच्यते। तदनुसृत्य उच्यमानः स्वरूपविशेषः, गुणविशेषः, आकारविशेषः, एतत् सर्वं प्रकारविशेषः सः भिन्नरूपेणैव भवति। अतः नानाभूताः इमाः विद्याः शब्दान्तरादिभिः तत्र तत्र उदितैरेव विद्यादिभेदसिद्धावपि। अतः यद्यपि शब्दः भिन्नः, शाण्डिल्यं दहरः इत्येवं रूपेण विद्यायां शब्दः भिन्नभिन्नरूपेण उच्यते। अतः तेनैव विद्याभेदः सिद्ध एव। विद्याभेदस्य साधनं किमपि नापेक्षितं। तथापि किमर्थम् अत्र विद्याभेदः संसाद्य उक्तः इति चेत् केवलं शब्दः एव न, सः शब्दः विधिः अपि भिन्नभिन्नरूपेण भवति। विधिः अपि अत्र विधेयरूपेण ब्रह्मविद्या भवति इति साधनार्थम्। यथा कर्मकाण्डे प्रत्येकं कर्म विधेयं, तथा ब्रह्मविद्यायामपि प्रत्येकं ब्रह्मविद्या विधेया भवति। शाण्डिल्यविद्यायामपि शाण्डिल्यविद्यायाः विधेयत्वं, दहरविद्यायाः विधेयत्वं। कथं विधेयत्वं साध्यते इति चेत् उपासीत, ध्यायीत इति सर्वत्रापि विधिवाचकप्रत्ययः अपि उपपाद्यमानः वर्तते। अतः उपासनमपि कर्मविधानवत् विधेयमेव भवति इति एतासां ब्रह्मविद्यानां विधेयत्वसाधनार्थं विधेयत्वम् अस्त्येव इत्येतत् उपपादनार्थम् अत्र ब्रह्मविद्यानां भेदः दर्शितः। किञ्च दर्शयति कथम् इति। ब्रह्मप्राप्तिहेतुभूतं वेदान्तोदितं ज्ञानम् अविधेयम् इति कुदृष्टिनां यत् उपपादनं वर्तते तन्निरासार्थम् अत्र ब्रह्मविद्यानां भेदः साधितः। पुनः अपि अत्र उपपादनं कृतं, विधेयत्वं वर्तते इति। कथं? सूत्रस्य अर्थवर्णनपुरस्सरम् उपपादयति। यतोहि सिद्धान्तसूत्रमिदं नाना सद्विद्या, भूमविद्या, दहरविद्या इत्यादिकाः नाना भिन्नभिन्नाः नानाभूताः कुतः? ब्रह्मणः एकत्वेपि शब्दादिभेदात्। एकत्र सदिति विद्या ब्रह्मविद्या, एकत्र ब्रह्मैव भूमा इति उच्यते, अपरत्र दहरमिति उच्यते, दहरोऽस्मिन्नन्तर आकाशः इत्यादिरूपेण। अतः अपरत्र अपहतपाप्मत्वादिगुणानाम् उपपादनम् उच्यते। अतः अपहतपाप्मत्वादि शब्दभेदात्
नानाभूताः ब्रह्मविद्याः शब्दादिभेदादित्युक्तं खलु शब्दः अभूत् आदिशब्देन किं ग्राह्यं तदपि दर्शयति अभ्यासः संख्या गुणः प्रक्रिया नामधेयं सर्वमपि भिन्नं भिन्नम् एकत्र अभ्यासः भिन्नभिन्नः उच्यते अभ्यासः इति चेत् पुनः पुनः अनुसन्धानं परमपुरुषस्य एकत्र भूमत्वेन रूपेण पुनः पुनः अनुसन्धानम् अपरत्र दहरान्तर्वर्तित्वेन रूपेण वारं वारम् अनुसन्धानम् अतः अभ्यासः अपि भिन्नभिन्नप्रकारः भवति संख्या अपि भिन्नभिन्नप्रकारः तत्र तत्र उपपाद्यमानगुणाः अपि अपहतपापत्वादयः गुणाः अपि भिन्नभिन्नाः सद्विद्यायां या प्रक्रिया सा प्रक्रिया दहरविद्यायां न भवति दहरविद्यायां या प्रक्रिया सा प्रक्रिया भूमविद्यायां न भवति अतः प्रक्रियाः अपि भिन्नभिन्नाः भवन्ति प्रक्रियाभेदादपि विद्याभेदः एवञ्च एकैकत्र एकैकं नामधेयं भवति ब्रह्मविद्यायाः एव अतः नामधेयभेदादपि संख्याभेदः इति चेत् संख्या इति चेत् प्रथमा द्वितीया तृतीया इत्येवं रूपेण गुणानां संख्या तत्र परब्रह्म तत्त्वस्य उपपादनवेलायां तदीयप्रकाराणां गुणानां संख्या भिन्नभिन्ना भवति एकत्र गुणाष्टकविशिष्टत्वेन रूपेण उपपादनम् अपरत्र असंख्यगुणविशिष्टत्वेन रूपेण उपपादनम् अपरत्र सौशील्यादिगुणविशिष्टत्वेन रूपेण उपपादनम् इति तत्र तत्र संख्याभेदः अपि भवति यत् गुणभेदोऽपि भवति प्रक्रियाभेदोऽपि भवति नामधेयभेदोऽपि भवति अतः शब्दादीत्यनेन आदिशब्देन एतेषामपि ग्रहणं कर्तव्यम् अतः अयं ब्रह्मविद्या शब्दादिभेदात् भिन्ना एव इति नानाशब्दादिभेदात् एकसूत्रात्मकम् इदं शब्दादिभेदाधिकरणं सम्पूर्णम् तदग्रे विकल्पाधिकरणम् विकल्पो अविशिष्टफलत्वात् इति इदमपि एकसूत्रात्मकमेव अधिकरणम् सूत्रद्वयं सत्यं विकल्पो अविशिष्टफलत्वात् काम्यास्तु यथा कामं समुच्चीयेरन् नवा पूर्वहेत्वभावात् इति सूत्रद्वयात्मकम् इदम् पंचविंशम् अधिकरणम् तत् योग्यमेव किया आलोकयामः विकल्पाधिकरणम् तदादौ अस्य अधिकरणस्यापि पारायणम् सद्विद्या भूमविद्यादिकानां ब्रह्मप्राप्तिफलानाम् एकस्मिन् पुरुषे समुच्चयोऽपि संभवति न इति संशयः अग्निहोत्रदर्शपूर्णमासज्योतिष्ठोमादीनां स्वर्गैकफलानां तत्र भूयस्त्वापेक्षया यथा एकस्मिन् पुरुषे समुच्चयो दृश्यते तथात्रापि ब्रह्मानुभवभूयस्त्वापेक्षया एकस्मिन् पुरुषे समुच्चयः संभवति इति पूर्वः पक्षः देशतः कालतः स्वरूपतश्चानवच्छिन्न आनन्दस्वरूप ब्रह्मानुभवः सर्वासां परविद्यानां फलं तच्च एकया विद्यया अवाप्तमिति एकस्मिन् पुरुषे विद्यान्तरमुच्चयः प्रयोजनाभावाच्च न संभवति इति सर्वासां विकल्पः इति प्राद्धान्तः सूत्रमविव्याख्यातम् काम्यस्तु यथा कामं समुच्चीयेरन् न वा पूर्वहेत्वभावात् ब्रह्मप्राप्तिव्यतिरिक्तफला विद्याः काम्याः तास्तु यथेष्टं समुच्चीयन् विकल्पेन वा पूर्वहेत्वभावात्
तत् फलस्य अपरिमितत्व पूर्वहेत्वभावात् तत् फलस्य फलस्य अपरिमित परिमिति फलस्य परिमितफलत्वाभावात् भूयस्त्वापेक्षया समुच्चयः सम्भवति इत्यर्थः। इति विकल्पाधिकरणम्। सर्वासां विद्यानां तु फलम् एकमेव ब्रह्मप्राप्तिः। अतः ब्रह्मप्राप्तिफलाः ब्रह्मविद्याः। परन्तु ब्रह्मप्राप्ति कामनावान् यः उपासकः पुरुषः वर्तते, उपास्यं परं ब्रह्म, उपास्यस्य उपासनेन उपासकः उपास्यमेव प्राप्नोति, ब्रह्मैव अधिगच्छति। अतः ब्रह्मैव फलं, फलं तु समानं, तथापि फलं तु पुरुषे एव समायाति। तत्र पुरुषः नाम उपासकः एकस्मिन्नेव पुरुषे एतासां ब्रह्मप्राप्तिफलानां समुच्चयः सम्भवति उत न इति प्रश्नः। ब्रह्मप्राप्तिरूपमेव फलं, विद्याः भिन्नभिन्नाः, फलमपि एष एव प्राप्नोति। एतस्याः विद्यायाः परस्तात् प्राप्तं फलम्, अपरविद्यातः प्राप्तं फलम्, फलम् एकं, परन्तु एकस्मिन् पुरुषे समुच्चयः भवति उत न, तत्र तरतमभावः भवति वा? समुच्चयः नाम एकस्मिन्नेव पुरुषे सर्वासां फलानाम् एकवद्भावः, एकस्वरूपेणैव सम्भवः। यतोहि फलं तु एकमेव खलु ब्रह्मप्राप्तिः। कः अधिगच्छति? उपासकः प्राप्नोति। उपासकः प्राप्नोति इति चेत् एतस्याः ब्रह्मविद्याः परस्तादपि प्राप्नोति, तस्याः ब्रह्मविद्याः परस्तादपि प्राप्नोति। भवान् एतां ब्रह्मविद्यामपि अधिगच्छति, एतां ब्रह्मविद्यामपि अधिगच्छति, तर्हि फलम् उभयस्मादपि प्राप्यमानम् एकमेव भवेत् खलु। तर्हि एतासां सर्वासामपि फलानाम् उपासके एकवद्भावः समुच्चयः भवेत्। समुच्चयः भवति उत न इति प्रश्नः। कुत्र? उपासके। अतः स्पष्टयन्ति यत् एकस्मिन् पुरुषे समुच्चयोऽपि सम्भवति उत न इति प्रश्नः। समुच्चयः सम्भवति कथम् इति चेत् कर्मकाण्डेऽपि समुच्चयो भवति। अतः यत्रापि अग्निहोत्रं जुहोति तेनापि प्राप्नोति स्वर्गं, ज्योतिष्ठोमं जुहोति तेनापि प्राप्नोति स्वर्गमेव फलम्, दर्शपूर्णमासं करोति तेनापि प्राप्नोति स्वर्गमेव फलम्। अत्र एकमेव फलं खलु, कर्म त्रयमपि एष एव करोति, एक एव करोति। अग्निहोत्रमपि करोति, दर्शपूर्णमासमपि करोति, ज्योतिष्ठोममपि करोति। प्राप्यमानं फलम् एकवद्भावमेव प्राप्नोति, समुच्चयमेव प्राप्नोति। अतः समुच्चयरूपेण एकवद्भावेन एकस्य कृते एव एतेषां त्रयाणामपि अनुष्ठानफलरूपेण विद्यमानानां प्राप्तिः भवति। अतः समुच्चयः इति पूर्वपक्षिणाम् आशयः। कथं? पश्यतु, अग्निहोत्र दर्शपूर्णमास ज्योतिष्ठोमादीनां स्वर्गैकफलानां
तत्र भूयस्त्वापेक्षया यथा एकस्मिन् पुरुषे समुच्चयो दृश्यते फलम् एकमेव भिन्न भिन्न इति अपि वक्तुं न शक्यते स्वर्ग एव अतः स्वर्गफलक अनुष्ठानेन प्राप्यमाणफलं स्वर्गप्राप्तिरूपमेव खलु भवति अतः समुच्चयो दृश्यते तथा अत्रापि ब्रह्मानुभव भूयस्त्वापेक्षया एकस्मिन् पुरुषे समुच्चयः सम्भवति अतः ब्रह्मानुभवः एकस्मिन्नेव भवति उपासके सः भिन्न भिन्न विद्यायाः परस्तात् भूयो भूय रूपेण नाम अधिकादधिकरूपेण भवति आधिक्यरूपेणैव भवति भूम्नरूपेणैव भवति अतः स्पष्टयन्ति पश्यन्तु ब्रह्मानुभवे भूयस्त्वापेक्षया एकस्मिन्नेव पुरुषे समुच्चयः भिन्न भिन्न विद्यायाः परस्तादपि एषः ब्रह्मतत्त्वस्यैव उपासनं करोति ब्रह्मतत्त्वस्य भिन्न भिन्न विद्यायाः परस्तात् समुच्चयं प्राप्तवान् एकरीत्यानुभवं प्राप्तवान् अतः एषः पश्यतु अत्र यत् ब्रह्मप्राप्ति भूयस्त्वापेक्षया एकस्मिन् पुरुषे समुच्चयः सम्भवति इति पूर्वः पक्षः परन्तु सिद्धान्तः समुच्चयो न भवति कथं देशतः कालतः स्वरूपतश्च अनवच्छिन्नानन्दस्वरूप ब्रह्मानुभवः फलं किमिति चेत् ब्रह्मानुभवः ब्रह्मानुभवः चेत् सः कीदृशः तस्य विच्छिन्नता एव न भवति तथा भवति अनवच्छिन्नरूपेण छेद नाम अनूचानरूपेण सततरूपेण यत् आनन्दस्य अनुभवः कीदृशस्य आनन्दस्य ब्रह्मानन्दस्य परमपुरुषानन्दस्य तदेव खलु फलं एतस्य तत्र देशतः कालतः अपि विच्छेदः नास्ति यस्मिन् कस्मिन्नपि देशे भवतु सः तादृशमेव अनुभवं प्राप्नोति यस्मिन् कस्मिन्नपि काले भवतु तदानीमपि तादृश एव अनुभवः अतः स्पष्टयति देशतः कालतः स्वरूपतश्च अनवच्छिन्न आनन्दस्वरूप ब्रह्मानुभवः तदेव फलं सर्वासां परविद्यानां फलं सर्वासामपि परविद्यानाम् इदमेव फलं ब्रह्मप्राप्तिरूपमेव फलं परमपुरुषस्य सतत अनुसन्धानमेव फलं तत्र एकया विद्यया अवाप्तमपि एकस्मिन् पुरुषे एकया विद्यया तदेव अवाप्तम् एकस्मिन् पुरुषे ब्रह्मस्वरूपस्य अनुसन्धानमेव सततरूपेण प्राप्यमानम् अनवच्छिन्न आनन्द अनुभवः एव अवाप्तमपि एकस्मिन् पुरुषे विद्यान्तरसमुच्चयः प्रयोजनाभावाच्च न सम्भवति तत्र एकस्मिन्नेव पुरुषे एकस्याः विद्यायाः उपासनस्य फलेनैव सतत अनुसन्धानरूपेण परमपुरुषस्य अनुसन्धानं सः अवाप्नोति सतत अनुसन्धानरूपेण सः तत्तादृशम् अनुभवम् अधिगच्छत्येव तत्र अतः सर्वासां परविद्यानां फलं तदेव परन्तु एकस्मिन् पुरुषे विद्यान्तरसमुच्चयस्य किमपि प्रयोजनं नास्ति यद्यपि तस्याः विद्यायाः परस्तादपि ब्रह्म भूयरूपेण अनुभवं प्राप्नोति ब्रह्मतत्त्वस्य अनुभवमेव भूयो भूयः अधिकरूपेण अवाप्नोति एवं शाण्डिल्यविद्यातः एवमेव परन्तु तत्र समुच्चये किमपि प्रयोजनं नास्ति खलु अत्र शाण्डिल्यविद्यायां तदुक्तस्वरूपरूपेणैव तदीयस्य तदुक्तस्य ब्रह्मानुभवस्य अनुभवं प्राप्नोति तस्यैव ब्रह्मतत्त्वस्य भूमविद्यायामपि अनुभवं प्राप्नोति परन्तु भूमविद्यायां प्राप्यमाण अनुभवः
यः वर्तते सः अन्यविद्यातः प्राप्यमान ब्रह्म अनुभव अपेक्षया भिन्नः एव भवति। अतः विद्यांतरसमुच्चयः प्रयोजनाभावाच्च न संभवति। सर्वासां विकल्पः इति सिद्धान्तः। नाम सर्वासां विद्यानां तत्र समुच्चयः नापेक्षितः, तत्र तु विकल्पः एव। तस्यां विद्यायां ये गुणाः कीर्तिताः, ये स्वरूपाः प्रोक्ताः, तत्स्वरूपविशिष्टत्वेन रूपेण इव तस्याः विद्यायाः अनुभवः एतस्य कृते उपासकस्य कृते भवति। उपासके अन्यविद्यानां समुच्चयेन किमपि प्रयोजनं नास्ति। अन्यविद्यानां समुच्चय अभावे सत्येव तत्र फलं भवति। नाम भूयो भूयरूपेण विभिन्नप्रकाररूपेण विश्वस्वरूपरूपेण सह ब्रह्म अनुभवं कर्तुम् अर्हति। अतः न संभवति सर्वासां विद्यानां तु विकल्पः एव इति राद्धान्तः। विकल्पः अविशिष्टफलत्वात्। कुतः? अविशिष्टफलत्वात्। काम्यास्तु यथा कामं समुच्चयेन न वा पूर्वहेत्वाभावात् न वा पूर्वहेत्वभावात् ब्रह्मव्यतिरिक्तफला विद्याः काम्याः। ಆಮೇಲೆ ಬ್ರಹ್ಮ ವ್ಯತಿರಿಕ್ತ ಪರಿಸಂಧಿ ಆಚಾ ಬ್ರಹ್ಮ ವ್ಯತಿರಿಕ್ತ ಫಲಾಹ ವಿದ್ಯಾಃ ಕಾಮ್ಯಾಃ। ಬ್ರಹ್ಮ ಪ್ರಾಪ್ತಿ ರೂಪಂ ಫಲಂ ಯತ್ರ ಭವತಿ ತದೇವ ಸ್ವರೂಪತಃ ಪ್ರಾಪ್ಯಮಾನಂ ಭವತಿ। ಅನ್ಯತ್ ಸರ್ವಂ ತು ಯಶಃ ಕಾಮಯತೆ ಅತಃ ತತ್ ಪ್ರಾಪ್ನೋತಿ। कुत्र काम्यकर्माणि यद्भवन्ति तत्र सर्वत्रापि फलाः काम्याः भवन्ति। फलाः काम्याः भवन्ति, अतः तेषां समुच्चयः शक्यो भवति। अत्र फलानां काम्यत्वं नास्ति, अतः समुच्चयत्वं न भवति। तत् स्पष्टयन्ति। तास्तु यथेष्टं समुच्चयेरन् विकल्प्येरन् वा पूर्वहेत्वभावात् तस्य फलस्य अपरिमितत्वाभावात् भूयस्त्वापेक्षया समुच्चयः संभवति इत्यर्थः। तस्य फलस्य अपरिमितं वा फलस्य परिमितं वा? तत्फलस्य अपरिमितत्वाभावात् योजनीयं वा? तत्फलस्य अपरिमितत्व अभावात्। नाम काम्यफलानां परिमितत्वं नास्ति, अपरिमितत्वमेव। अपरिमितत्व अभावात् तत्फलस्य अपरिमितत्वाभावात् नाम परिमितत्वात् भूयस्त्वं नास्ति। भूयस्त्वापेक्षया समुच्चयः संभवति। भूयः इत्येवं रूपेण विद्यमानं तु अधिकादधिकं तत् अपरिमितम् इत्यर्थः। अपरिमितं यद्वर्तते तदपेक्षया तु इदं तु परिमितं भवति, अतः अत्र समुच्चयः शक्यते काम्यकर्मादिषु। अत्र तु फलं तु भूयो भूयरूपेण भूयो भूयः इत्येवं रूपेण अधिकादधिकम् इत्येवं रूपेण विद्यमानत्वात् एक एव ब्रह्मविद्या भवतु, तया प्राप्यमानं फलं तु अपरिमितमेव। अतः तत्र समुच्चयः नापेक्षितः इत्यर्थः इति। तत् समुच्चयेन किमपि प्रयोजनं नास्ति, अतः नापेक्षितम् इत्यभिप्रायः। तत्र तु भिन्न भिन्न कर्मणा प्राप्यमाण फलम् एकस्मात् अधिकम् अपरम् अपरस्मात् अधिकम् अपरम् इत्येवं रूपेण सर्वं मिलित्वा अधिकं भवति। एक एव दर्शपूर्णमासमपि करोति, ज्योतिष्ठोमपि करोति, अग्निहोत्रमपि करोति, तदानीं तु तेन प्राप्यमानं स्वर्गरूपं फलं
अग्निहोत्रात् प्राप्यमानफलापेक्षया अधिकं भवति। नाम कोऽर्थः एतेन किञ्चित् प्राप्यते, अन्यस्मात् किञ्चित् प्राप्यते, दर्शपूर्णमासात् इतोपि अधिकं प्राप्नोति, एवञ्च आहत्य अधिकं भवति। अत्र तु एवं नास्ति, एका एव ब्रह्मविद्या, तस्मात् प्राप्यमानं फलं ब्रह्मैव, ब्रह्म तु अपरिमितम्, अतः अपरिमितत्वात् समुच्चयस्य अपेक्षा तत्र नास्ति। परिमितत्वादेव काम्यकर्मादिषु समुच्चयः क्रियते इत्यभिप्रायः इति। अतः भूयस्त्वापेक्षया समुच्चयः तत्र सम्भवति, अत्र तु न सम्भवति इत्यभिप्रायः इति। विकल्पो विशिष्टफलत्वात् काम्यास्तु यथा कामं समुच्चीयेरन् न वा पूर्वहेत्वभावात् इति सूत्रद्वयात्मकं विकल्पाधिकरणं सम्पूर्णं तदग्रे यथाश्रयभावाधिकरणं